आदित्यलोकमान् तस्यास्तिकायां मध्ये परमात्मा व्यवस्थितः सब्रह्मस्य वस्सारस्वेन्द्रस्योक्षरपरमश्वरान् यो पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रभावा पुष्पवान् प्रजावान् पुष्पवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति अग्निर्वामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति असो वै तपन्नवामायतनम् आयतनवान् भवति यो उष्णतपनमायतनं वेद आयतनवान् भवति आपो वा उष्णतपनमायतनम् आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति चन्द्रमा वा पामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान्